जय जय श्री सुदर्शन। इदु श्री भूस्तुतिः स्टेप 4। श्रीमान् वेंकटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। संकल्पकल्पलतिकामवधिं क्षमायाः स्वेच्छावराहमहिषीं सुलभानुकम्पाम् विश्वस्य मातरमकिञ्चन कामधेनुं विश्वम्भरामशरणः शरणं प्रपद्ये। संकल्पकल्पलतिकामवधिं क्षमायाः स्वेच्छावराहमहिषीं सुलभानुकम्पाम् विश्वस्य मातरमकिञ्चन कामधेनुं विश्वम्भरामशरणः शरणं प्रपद्ये। संकल्पकल्पलतिकामवधिं क्षमायाः स्वेच्छावराहमहिषीं सुलभानुकम्पाम् विश्वस्य मातरमकिञ्चन कामधेनुं विश्वम्भरामशरणः शरणं प्रपद्ये। त्वां व्याहृतिः प्रथमतः प्रणवः प्रियं ते संवेदयत्यखिलमन्त्रगणस्तमेव इत्थं प्रतीतविभवामितरेष्विदानीं स्तोतुं यथावदवनेकैवार्हति त्वां। त्वां व्याहृतिः प्रथमतः प्रणवः प्रियं ते संवेदयत्यखिलमन्त्रगणस्तमेव इत्थं प्रतीतविभवामितरेष्विदानीं स्तोतुं यथावदवनेकैवार्हति त्वां। त्वां व्याहृतिः प्रथमतः प्रणवः प्रियं ते संवेदयत्यखिलमन्त्रगणस्तमेव इत्थं प्रतीतविभवामितरेष्विदानीं स्तोतुं यथावदवनेकैवार्हति त्वां। नित्यं हिताहितविपर्ययबद्धभावे त्वद्वीक्षणैकविनिवर्त्य बहुव्यपाये मुग्धाक्षरैरखिलधारिणि मोदमाना मातस्तनन्धयधियं मयि वर्तयेथाः। नित्यं हिताहितविपर्ययबद्धभावे त्वद्वीक्षणैकविनिवर्त्य बहुव्यपाये मुग्धाक्षरैरखिलधारिणि मोदमाना मातस्तनन्धयधियं मयि वर्तयेथाः। नित्यं हिताहितविपर्ययबद्धभावे त्वद्वीक्षणैकविनिवर्त्य बहुव्यपाये मुग्धाक्षरैरखिलधारिणि मोदमाना मातस्तनन्धयधियं मयि वर्तयेथाः। संकल्पकिङ्करचराचरचक्रवालं सर्वातिशायिनमनन्तशयस्य पुंसः भूमानमात्मविभवैः पुनरुक्तयन्ति वाचामभूमिरपि भूमिरसि त्वमेका। संकल्पकिङ्करचराचरचक्रवालं सर्वातिशायिनमनन्तशयस्य पुंसः भूमानमात्मविभवैः पुनरुक्तयन्ति वाचामभूमिरपि भूमिरसि त्वमेका। संकल्पकिङ्करचराचरचक्रवालं सर्वातिशायिनमनन्तशयस्य पुंसः भूमानमात्मविभवैः पुनरुक्तयन्ति वाचामभूमिरपि भूमिरसि त्वमेका। वेदस्तृणावधिविहारपरिच्छदं ते विश्वं चराचरतया व्यतिभिद्यमानम्
अम्बत्वदाश्रिततया परिपोषयन्ती विश्वम्भरस्य दयितासि तदेकनामा वेदस्तृणावधिविहारपरिच्छदं ते विश्वं चराचरतया व्यतिभिद्यमानम् अम्बत्वदाश्रिततया परिपोषयन्ती विश्वम्भरस्य दयितासि तदेकनामा वेदस्तृणावधिविहारपरिच्छदं ते विश्वं चराचरतया व्यतिभिद्यमानम् अम्बत्वदाश्रिततया परिपोषयन्ती विश्वम्भरस्य दयितासि तदेकनामा सर्वं सहेत्यवनिरित्यचलेति मातः विश्वम्भरेति विपुलेति वसुन्धरेति अन्यानि चान्यविमुखान्यभिधानवृत्त्या नामान्यमूनि कथयन्ति तवानुभावम् सर्वं सहेत्यवनिरित्यचलेति मातः विश्वम्भरेति विपुलेति वसुन्धरेति अन्यानि चान्यविमुखान्यभिधानवृत्त्या नामान्यमूनि कथयन्ति तवानुभावम् सर्वं सहेत्यवनिरित्यचलेति मातः विश्वम्भरेति विपुलेति वसुन्धरेति अन्यानि चान्यविमुखान्यभिधानवृत्त्या नामान्यमूनि कथयन्ति तवानुभावम् तापान् क्षिपन् प्रसविता सुमनो गणानां प्रच्छाय शीतलतलः प्रदिशन् फलानि त्वत्सङ्गमाद्भवति माधविलब्धपोषः शाखाशतैरधिगतो हरिचन्दनोऽसौ तापान् क्षिपन् प्रसविता सुमनो गणानां प्रच्छाय शीतलतलः प्रदिशन् फलानि त्वत्सङ्गमाद्भवति माधविलब्धपोषः शाखाशतैरधिगतो हरिचन्दनोऽसौ तापान् क्षिपन् प्रसविता सुमनो गणानां प्रच्छाय शीतलतलः प्रदिशन् फलानि त्वत्सङ्गमाद्भवति माधविलब्धपोषः शाखाशतैरधिगतो हरिचन्दनोऽसौ स्मेरेण वर्धितरसस्य मुखेन्दुना ते निस्पन्दतां विजहतो निजया प्रकृत्या विश्रान्तिभूमिरसितत्वतरङ्गपङ्क्तेः वेलेव विष्णुजलधेरपृथग्भवन्ति स्मेरेण वर्धितरसस्य मुखेन्दुना ते निस्पन्दतां विजहतो निजया प्रकृत्या विश्रान्तिभूमिरसितत्वतरङ्गपङ्क्तेः वेलेव विष्णुजलधेरपृथग्भवन्ति स्मेरेण वर्धितरसस्य मुखेन्दुना ते निस्पन्दतां विजहतो निजया प्रकृत्या विश्रान्तिभूमिरसितत्वतरङ्गपङ्क्तेः वेलेव विष्णुजलधेरपृथग्भवन्ति स्वाभाविके वसुमतिश्रुतिभिर्विभाव्ये पत्युर्महिम्नि भवतीं प्रतिपन्नवासाम् शङ्के विमानवहनप्रतिमासमानाः स्तम्भेरमप्रभृतयोऽपि वहन्ति सत्त्वाः स्वाभाविके वसुमतिश्रुतिभिर्विभाव्ये पत्युर्महिम्नि भवतीं प्रतिपन्नवासाम् शङ्के विमानवहनप्रतिमासमानाः स्तम्भेरमप्रभृतयोऽपि वहन्ति सत्त्वाः स्वाभाविके वसुमतिश्रुतिभिर्विभाव्ये पत्युर्महिम्नि भवतीं प्रतिपन्नवासाम् शङ्के विमानवहनप्रतिमासमानाः स्तम्भेरमप्रभृतयोऽपि वहन्ति सत्त्वाः सम्भावयन्मधुरिपुः प्रणयानुरोधात्
वक्षस्थलेन वरुणालय राजकन्याम् विश्वम्भरे बहुमुख प्रतिपन्न भोगः शेषात्मना तु भवतीं शिरसा दधाति सम्भावयन्मधुरिपुः प्रणयानुरोधात् वक्षस्थलेन वरुणालय राजकन्याम् विश्वम्भरे बहुमुख प्रतिपन्न भोगः शेषात्मना तु भवतीं शिरसा दधाति सम्भावयन्मधुरिपुः प्रणयानुरोधात् वक्षस्थलेन वरुणालय राजकन्याम् विश्वम्भरे बहुमुख प्रतिपन्न भोगः शेषात्मना तु भवतीं शिरसा दधाति क्रीडावराहदयिते कृथिनः क्षितीन्द्राः सङ्क्रन्दनस्तदितरेऽपि दिशामधीशाः आमोदयन्ति भुवनान्यलिकाश्रितानाम् अम्ब त्वदङ्घ्रिरजसां परिणामभेदैः क्रीडावराहदयिते कृथिनः क्षितीन्द्राः सङ्क्रन्दनस्तदितरेऽपि दिशामधीशाः आमोदयन्ति भुवनान्यलिकाश्रितानाम् अम्ब त्वदङ्घ्रिरजसां परिणामभेदैः क्रीडावराहदयिते कृथिनः क्षितीन्द्राः सङ्क्रन्दनस्तदितरेऽपि दिशामधीशाः आमोदयन्ति भुवनान्यलिकाश्रितानाम् अम्ब त्वदङ्घ्रिरजसां परिणामभेदैः भूतेषु यत्त्वदभिमानविशेषपात्रम् पोषं तदेव भजतीति विभावयन्तः भूतं प्रभूतगुणपञ्चकमाद्यमेतत् प्रायो निदर्शनतया प्रतिपादयन्ति भूतेषु यत्त्वदभिमानविशेषपात्रम् पोषं तदेव भजतीति विभावयन्तः भूतं प्रभूतगुणपञ्चकमाद्यमेतत् प्रायो निदर्शनतया प्रतिपादयन्ति भूतेषु यत्त्वदभिमानविशेषपात्रम् पोषं तदेव भजतीति विभावयन्तः भूतं प्रभूतगुणपञ्चकमाद्यमेतत् प्रायो निदर्शनतया प्रतिपादयन्ति कान्तस्तवैष करुणा जलधिः प्रजानाम् आज्ञातिलङ्घनवशादुपजातरोषः अह्नाय विश्वजननि क्षमया भवत्या सर्वावगाहनसहाम् उपयात्यवस्थाम् कान्तस्तवैष करुणा जलधिः प्रजानाम् आज्ञातिलङ्घनवशादुपजातरोषः अह्नाय विश्वजननि क्षमया भवत्या सर्वावगाहनसहाम् उपयात्यवस्थाम् कान्तस्तवैष करुणा जलधिः प्रजानाम् आज्ञातिलङ्घनवशादुपजातरोषः अह्नाय विश्वजननि क्षमया भवत्या सर्वावगाहनसहाम् उपयात्यवस्थाम् आश्वासनाय जगतां पुरुषे परस्मिन् आपन्नरक्षणदशामभिनेतु कामे अन्तर्हितेतरगुणादबलास्वभावात् औदन्वते पयसि मज्जनमभ्यनैषीः आश्वासनाय जगतां पुरुषे परस्मिन् आपन्नरक्षणदशामभिनेतु कामे अन्तर्हितेतरगुणादबलास्वभावात् औदन्वते पयसि मज्जनमभ्यनैषीः आश्वासनाय जगतां पुरुषे परस्मिन् आपन्नरक्षणदशामभिनेतु कामे
अन्तर्हितेतरगुणादबलास्वभावात् औदन्वते पयसि मज्जनमभ्यनैषीः पूर्वं वराहवपुषा पुरुषोत्तमेन प्रीतेन भोगि सदने समुदीक्षितायाः पादाहताः प्रलयवारिधयस्तवासन् उद्वाहमङ्गलविधे रुचिता मृदङ्गाः पूर्वं वराहवपुषा पुरुषोत्तमेन प्रीतेन भोगि सदने समुदीक्षितायाः पादाहताः प्रलयवारिधयस्तवासन् उद्वाहमङ्गलविधे रुचिता मृदङ्गाः पूर्वं वराहवपुषा पुरुषोत्तमेन प्रीतेन भोगि सदने समुदीक्षितायाः पादाहताः प्रलयवारिधयस्तवासन् उद्वाहमङ्गलविधे रुचिता मृदङ्गाः व्योमातिलङ्घिनि विभोः प्रलयाम्बुराशौ वेशन्तलेश इव मातुमशक्यमूर्तेः सद्यः समुद्रवसने सरसैरकार्षीः आनन्दसागरमपारमपाङ्गपातैः व्योमातिलङ्घिनि विभोः प्रलयाम्बुराशौ वेशन्तलेश इव मातुमशक्यमूर्तेः सद्यः समुद्रवसने सरसैरकार्षीः आनन्दसागरमपारमपाङ्गपातैः व्योमातिलङ्घिनि विभोः प्रलयाम्बुराशौ वेशन्तलेश इव मातुमशक्यमूर्तेः सद्यः समुद्रवसने सरसैरकार्षीः आनन्दसागरमपारमपाङ्गपातैः दंश्राविदारितमहासुरशोणिताङ्कैः अङ्गैः प्रियस्तव दधे परिरम्भलीलाम् सा ते पयोधिजलकेलिसमुत्थितायाः सैरन्ध्रिकेव विदधे नवमङ्गरागम् दंश्राविदारितमहासुरशोणिताङ्कैः अङ्गैः प्रियस्तव दधे परिरम्भलीलाम् सा ते पयोधिजलकेलिसमुत्थितायाः सैरन्ध्रिकेव विदधे नवमङ्गरागम् दंश्राविदारितमहासुरशोणिताङ्कैः अङ्गैः प्रियस्तव दधे परिरम्भलीलाम् सा ते पयोधिजलकेलिसमुत्थितायाः सैरन्ध्रिकेव विदधे नवमङ्गरागम् अन्योन्यसंवलनजृम्भिततूर्यघोषैः संवर्तसिन्धुसलिलैर्विहिताभिषेका एकातपत्रयसि विश्वमिदं गुणैः स्वैः अध्यास्य भर्तुरधिकोन्नतमंसपीठम् अन्योन्यसंवलनजृम्भिततूर्यघोषैः संवर्तसिन्धुसलिलैर्विहिताभिषेका एकातपत्रयसि विश्वमिदं गुणैः स्वैः अध्यास्य भर्तुरधिकोन्नतमंसपीठम् अन्योन्यसंवलनजृम्भिततूर्यघोषैः संवर्तसिन्धुसलिलैर्विहिताभिषेका एकातपत्रयसि विश्वमिदं गुणैः स्वैः अध्यास्य भर्तुरधिकोन्नतमंसपीठम् भर्तुस्तमालरुचिरे भुजमध्यभागे पर्यायमौक्तिकवती पृषतैः पयोधेः तापानुबन्धशमनी जगतां त्रयाणां तारापथे स्फुरसि तारकिता निषेव भर्तुस्तमालरुचिरे भुजमध्यभागे पर्यायमौक्तिकवती पृषतैः पयोधेः
तापानुबन्धशमनी जगतां त्रयाणां तारापथे स्फुरसि तारकिता निषेव भर्तुस्तमालरुचिरे भुजमध्यभागे पर्यायमौक्तिकवती पृषतैः पयोधेः तापानुबन्धशमनी जगतां त्रयाणां तारापथे स्फुरसि तारकिता निषेव आसक्तवासवशरासनपल्लवैस्त्वां संवृद्धयेषु भतटिद्गुणजालरम्यैः देवेश दिव्यमहिषीं धृतसिन्धुतो यैः जीमूतरत्नकलशैरभिषिञ्चति द्यौः आसक्तवासवशरासनपल्लवैस्त्वां संवृद्धयेषु भतटिद्गुणजालरम्यैः देवेश दिव्यमहिषीं धृतसिन्धुतो यैः जीमूतरत्नकलशैरभिषिञ्चति द्यौः आसक्तवासवशरासनपल्लवैस्त्वां संवृद्धयेषु भतटिद्गुणजालरम्यैः देवेश दिव्यमहिषीं धृतसिन्धुतो यैः जीमूतरत्नकलशैरभिषिञ्चति द्यौः आविर्मदैरमरदन्तिभिरुह्यमानां रत्नाकरेण रुचिरां रशनागुणेन मातस्त्रिलोकजननीं वनमालिनीं त्वां मायावराहमहिषीमवयन्ति सन्तः आविर्मदैरमरदन्तिभिरुह्यमानां रत्नाकरेण रुचिरां रशनागुणेन मातस्त्रिलोकजननीं वनमालिनीं त्वां मायावराहमहिषीमवयन्ति सन्तः आविर्मदैरमरदन्तिभिरुह्यमानां रत्नाकरेण रुचिरां रशनागुणेन मातस्त्रिलोकजननीं वनमालिनीं त्वां मायावराहमहिषीमवयन्ति सन्तः निष्कण्टकप्रशमयोहनिषेवणीयां छायाविशेषपरिभूतसमस्ततापां स्वर्गापवर्गसरणिं भवतीमुषन्ति स्वच्छन्दसूकरवधूम् अवधूतपङ्काम् निष्कण्टकप्रशमयोहनिषेवणीयां छायाविशेषपरिभूतसमस्ततापां स्वर्गापवर्गसरणिं भवतीमुषन्ति स्वच्छन्दसूकरवधूम् अवधूतपङ्काम् निष्कण्टकप्रशमयोहनिषेवणीयां छायाविशेषपरिभूतसमस्ततापां स्वर्गापवर्गसरणिं भवतीमुषन्ति स्वच्छन्दसूकरवधूम् अवधूतपङ्काम् गण्डोज्ज्वलां गहनकुन्तलदर्शनीयां शैलस्तनीं तरलनिर्झरलम्बहारां श्यामां स्वतस्त्रियुगसूकरगेहिनित्वं व्यक्तिं समुद्रवसनाम् उभयीं बिभर्षि गण्डोज्ज्वलां गहनकुन्तलदर्शनीयां शैलस्तनीं तरलनिर्झरलम्बहारां श्यामां स्वतस्त्रियुगसूकरगेहिनित्वं व्यक्तिं समुद्रवसनाम् उभयीं बिभर्षि गण्डोज्ज्वलां गहनकुन्तलदर्शनीयां शैलस्तनीं तरलनिर्झरलम्बहारां श्यामां स्वतस्त्रियुगसूकरगेहिनित्वं व्यक्तिं समुद्रवसनाम् उभयीं बिभर्षि निःसंशयैर्निगमसीमनिविष्णुपत्नी प्रख्यापितं भृगुमुखैर्मुनिभिः प्रतीतैः पश्यन्त्यनन्यपरधीरसंस्कृतेन सन्तः समाधिनयनेन तवानुभावम्
निःसंशयैर्निगमसीमनि विष्णुपत्नी प्रख्यापितं भृगुमुखैर्मुनिभिः प्रतीतैः पश्यन्त्यनन्यपरधीरसंस्कृतेन सन्तः समाधिनयनेन तवानुभावम् निःसंशयैर्निगमसीमनि विष्णुपत्नी प्रख्यापितं भृगुमुखैर्मुनिभिः प्रतीतैः पश्यन्त्यनन्यपरधीरसंस्कृतेन सन्तः समाधिनयनेन तवानुभावम् सञ्चोदिता करुणया चतुरः पुमर्थान् व्यातन्वती विविधमन्त्रगणोपगीता सञ्चिन्त्यसेव सुमतिस्थिरभक्तिबन्धैः अन्तर्बहिश्च बहुधा प्रणिधानदक्षैः सञ्चोदिता करुणया चतुरः पुमर्थान् व्यातन्वती विविधमन्त्रगणोपगीता सञ्चिन्त्यसेव सुमतिस्थिरभक्तिबन्धैः अन्तर्बहिश्च बहुधा प्रणिधानदक्षैः सञ्चोदिता करुणया चतुरः पुमर्थान् व्यातन्वती विविधमन्त्रगणोपगीता सञ्चिन्त्यसेव सुमतिस्थिरभक्तिबन्धैः अन्तर्बहिश्च बहुधा प्रणिधानदक्षैः क्रीडागृहीतकमलादिविशेषचिह्नां विश्राणिताभयकरामसुधे सभूतिम् दौर्गत्यदुर्विषविनाशसुधानदीं त्वां सञ्चिन्तयन् हि लभते धनदाधिकारम् क्रीडागृहीतकमलादिविशेषचिह्नां विश्राणिताभयकरामसुधे सभूतिम् दौर्गत्यदुर्विषविनाशसुधानदीं त्वां सञ्चिन्तयन् हि लभते धनदाधिकारम् क्रीडागृहीतकमलादिविशेषचिह्नां विश्राणिताभयकरामसुधे सभूतिम् दौर्गत्यदुर्विषविनाशसुधानदीं त्वां सञ्चिन्तयन् हि लभते धनदाधिकारम् उद्वेलकल्मषपरं परितादमर्षात् उत्तंसितेन हरिमञ्जलिनाप्यधृश्यम् आकस्मिकोऽयमधिगम्य यति प्रजानाम् अम्ब त्वदीयकरुणापरिणाम एव उद्वेलकल्मषपरं परितादमर्षात् उत्तंसितेन हरिमञ्जलिनाप्यधृश्यम् आकस्मिकोऽयमधिगम्य यति प्रजानाम् अम्ब त्वदीयकरुणापरिणाम एव उद्वेलकल्मषपरं परितादमर्षात् उत्तंसितेन हरिमञ्जलिनाप्यधृश्यम् आकस्मिकोऽयमधिगम्य यति प्रजानाम् अम्ब त्वदीयकरुणापरिणाम एव प्रत्येकमब्दनियुतैरपि दुर्व्यपोहात् प्राप्ते विपाकसमये जनितानुतापात् नित्यापराधनिवहाच्चकितस्य जन्तोः गन्तुं मुकुन्दचरणौ शरणं क्षमे त्वम् प्रत्येकमब्दनियुतैरपि दुर्व्यपोहात् प्राप्ते विपाकसमये जनितानुतापात् नित्यापराधनिवहाच्चकितस्य जन्तोः गन्तुं मुकुन्दचरणौ शरणं क्षमे त्वम् प्रत्येकमब्दनियुतैरपि दुर्व्यपोहात् प्राप्ते विपाकसमये जनितानुतापात् नित्यापराधनिवहाच्चकितस्य जन्तोः गन्तुं मुकुन्दचरणौ शरणं क्षमे त्वम्
त्राणाभिसन्धिसुभगेऽपि सदा मुकुन्दे संसारतन्त्रवहनेन विलम्बमाने रक्षाविधौ तनुभृतामनघानुकम्पा मातः स्वयं वितनुषे महतीमपेक्षाम् त्राणाभिसन्धिसुभगेऽपि सदा मुकुन्दे संसारतन्त्रवहनेन विलम्बमाने रक्षाविधौ तनुभृतामनघानुकम्पा मातः स्वयं वितनुषे महतीमपेक्षाम् त्राणाभिसन्धिसुभगेऽपि सदा मुकुन्दे संसारतन्त्रवहनेन विलम्बमाने रक्षाविधौ तनुभृतामनघानुकम्पा मातः स्वयं वितनुषे महतीमपेक्षाम् धर्मद्रुहं सकलदुष्कृतिसार्वभौमम् आत्मानभिज्ञमनुतापलवोज्झितं माम् वैतानसूकरपतेश्चरणारविन्दे सर्वं सहेननु समर्पयितुं क्षमात्वम् धर्मद्रुहं सकलदुष्कृतिसार्वभौमम् आत्मानभिज्ञमनुतापलवोज्झितं माम् वैतानसूकरपतेश्चरणारविन्दे सर्वं सहेननु समर्पयितुं क्षमात्वम् धर्मद्रुहं सकलदुष्कृतिसार्वभौमम् आत्मानभिज्ञमनुतापलवोज्झितं माम् वैतानसूकरपतेश्चरणारविन्दे सर्वं सहेननु समर्पयितुं क्षमात्वम् तापत्रयीं निरवधिं भवती दयार्द्राः संसारघर्मजनितां सपदि क्षिपन्तः मातर्भजन्तु मधुरामृतवर्षमैत्री मायावराहदयिते मयिते कटाक्षाः तापत्रयीं निरवधिं भवती दयार्द्राः संसारघर्मजनितां सपदि क्षिपन्तः मातर्भजन्तु मधुरामृतवर्षमैत्री मायावराहदयिते मयिते कटाक्षाः तापत्रयीं निरवधिं भवती दयार्द्राः संसारघर्मजनितां सपदि क्षिपन्तः मातर्भजन्तु मधुरामृतवर्षमैत्री मायावराहदयिते मयिते कटाक्षाः पत्युर्दक्षिणपाणिपङ्कजपुटे विन्यस्तपादाम्बुजा वामं पन्नगसार्वभौमसदृशं पर्यङ्कयन्ती भुजम् पोत्रस्पर्शलसत्कपोलफलका फुल्लारविन्दे क्षणा सा मे पुष्यतु मङ्गलान्यनुदिनं सर्वाणि सर्वं सः पत्युर्दक्षिणपाणिपङ्कजपुटे विन्यस्तपादाम्बुजा वामं पन्नगसार्वभौमसदृशं पर्यङ्कयन्ती भुजम् पोत्रस्पर्शलसत्कपोलफलका फुल्लारविन्दे क्षणा सा मे पुष्यतु मङ्गलान्यनुदिनं सर्वाणि सर्वं सः पत्युर्दक्षिणपाणिपङ्कजपुटे विन्यस्तपादाम्बुजा वामं पन्नगसार्वभौमसदृशं पर्यङ्कयन्ती भुजम् पोत्रस्पर्शलसत्कपोलफलका फुल्लारविन्दे क्षणा सा मे पुष्यतु मङ्गलान्यनुदिनं सर्वाणि सर्वं सः अस्येषाना जगत इति या श्रूयते विष्णुपत्नी तस्याः स्तोत्रं विरचितमिदं वेङ्कटेशेन भक्त्या श्रद्धा भक्ति प्रचय गुरुणा चेतसा संस्तुवानः
यद्यत्काम्यं सपदि लभते तत्र तत्र प्रतिष्ठाम् अस्येषाना जगत इति या श्रूयते विष्णुपत्नी तस्याः स्तोत्रं विरचितमिदं वेङ्कटेशेन भक्त्या श्रद्धाभक्तिप्रचय गुरुणा चेतसा संस्तुवानः यद्यत्काम्यं सपदि लभते तत्र तत्र प्रतिष्ठाम् अस्येषाना जगत इति या श्रूयते विष्णुपत्नी तस्याः स्तोत्रं विरचितमिदं वेङ्कटेशेन भक्त्या श्रद्धाभक्तिप्रचय गुरुणा चेतसा संस्तुवानः यद्यत्काम्यं सपदि लभते तत्र तत्र प्रतिष्ठाम् कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः। वादित्विपशिरोभङ्ग पञ्चानन पराक्रमः श्रीमान् वेङ्कटनाथार्यश्चिरं विजयतां भुवि। श्रीमते निगमान्त महादेशिकाय नमः।